सम्यक अस्ति भोजनम् इतोपि अधिकम् इक्षते इतोपि अधिकम् अन्यं किमपि इक्षते वान् अर्जुनः भवान् इक्षति किञ्चित् अपि किञ्चित् इक्षति भवान् पर्याप्तं खादतु भवान् इदं खादतु किम् अभवत् कुत्र पश्यति भवान् कथं हसति भवान् किम् इच्छति टोमेटो सास् इच्छति आम् हिन्दी वदति भवान् एषा खिचन्ति किम् उक्तवान् भवान् पुनः वदतु पुनः आम् सम्यक् भोजनमस्ति बहु शोभनम् भवान् खादतु इदं खादतु भवान् सास् चिल्लि पोटेटो अस्ति भवान् खादतु अत्र तु चिल्लि पोटेटो अस्ति मस्त् अस्ति